देवीमन्त्रस्य संहितार्क् मन्त्रपाठः। ॐ अहमेव स्वयमिदं वदाभिजुष्टं देवेभिरुतमानुषेभिः यं कामयेतन्तमुग्रं गृह्णामि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अथ पदपाठः। ॐ अहं एव स्वयम् इदं वदामि जुष्टं देवेभिः उत मानुषेभिः यं कामये तं उग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अथ क्रमपाठः। ॐ अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुत उत मानुषेभिरिति मानुषेभिः यं कामये